ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं जागृतो दृष्ट्वा युद्धाय संवस्थितौ दैवदच्च समागम्य द्रष्टुमभ्यागतोरणम् उपहम्य अब्रवीत् रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्तनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मकोगेशा तेजस्वी रश्मिभावनः एष देवान् सुरगणान् लोकान् पादिकमस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनदः यमस्योमो यमापतिः पितरो वशवस्साध्य यश्विनो मरुतो मनुः वायुर्वह्नि प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्य खगभूष कवस्तिमान् स्वर्णशत्रु सोपानो हिरण्यरेता दिवाकरः हरिदस्व सहस्राक्षि सप्तसप्ति मरीचिमान् तिमिरोन्मदन शम्भु दृष्टामार्ताण्ड अंशुमान् हिरण्यगर्भ शिशिर स्तवनो भास्करो रविः अग्निगर्भो शिशिरपुत्र शङ्खशिशिरनाशनः व्योमनामतमोभेदि दुःखचित् श्यामबालकः घनं वृष्टि अमां मृत्यो बिन्दवीधि प्लवङ्गमः आदमी मण्डले मृत्यु पिङ्गलः कविर्विश्वो महातेजो रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिमो विश्वभावनः तेजसाम् अपि तेजस्वी द्वादशात्मन नमस्तुते नमः पूर्वाय गिरये पश्चिमान् किरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशाना सुदेशाय सूर्याय आदित्यवर्षते वासुदेव सर्वभक्षाय रौद्राय वंशे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मिदात्मने ऋतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तस्वामी कराभाय वन्ये विश्वकर्मणे नमस्तमो दिष्विघ्नाय हृदये लोकसाक्षिणे नासायत्येष वैबोधं तदेव श्रुतिप्रभुः पायत्येष तपत्येष वर्षत्येष कमस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष शैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाच्च क्रतश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष विप्रभुः येन मापत्सु कृतोषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कच्चित् न वसीदति राघव पूजय स्वैन मेघाक्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं दत्त्वा युद्धेषु विजयिष्यसि अस्मिन् चने महाबाहो रावणं त्वं वधिष्यसि एवमुक्ता ददागस्य जगाम च यदा गतम् एतत्तुत्वा महातेजो नष्टशोको भवत् तदा तारयामास सुप्रीतो राघवं प्रियदात्मवान् आदित्यप्रेक्षयोक्तात् परमश्वमावतवान् त्रासम्य शिशुर्बोध धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुभागमत् सर्वयज्ञेन महता वधीदस्य सुधो भवत् अतरवरवधन्येक्षरामम् उदितमना परमं प्रेक्ष्यमाणः निशिशरपति संशयं विदित्वा स्वरगणमध्यगतो वचस्वरेति। ॐ मित्राय नमः, रवये नमः, सूर्याय नमः, ओम पानवे नमः, ओम खगाय नमः, ओम भूषणाय नमः, ओम हिरण्यगर्भाय नमः, ओम मरीचे नमः, ओम आदित्याय नमः, ओम सवित्रे नमः, ओम अर्काय नमः, ओम भास्कराय नमः, ओम छाया सुतलांबा समेत सूर्य नारायण स्वामिने नमः। ओम मित्राय नमः, रवये नमः, सूर्याय नमः, पानवे नमः, खगाय नमः, भूषणाय नमः, हिरण्यगर्भाय नमः, मरीचे नमः, आदित्याय नमः, सवित्रे नमः, अर्काय नमः, भास्कराय नमः, ओम छाया सुतलांबा समेत सूर्य नारायण स्वामिने नमः। ओम मित्राय नमः, रवये नमः, सूर्याय नमः, पानवे नमः, खगाय नमः, भूषणाय नमः, हिरण्यगर्भाय नमः, मरीचे नमः, आदित्याय नमः, सवित्रे नमः, अर्काय नमः, भास्कराय नमः, ओम छाया सुतलांबा समेत सूर्य नारायण स्वामिने नमः।